विष्णवेभ्यः नमो नमः माहात्म्यं हरिदासानां ये शृण्वन्ति पठन्ति च श्रीसद्गुरुरुवाच भगवन्नामबोधेन्द्रस्वामिने गुरवे मम समर्प्यते भक्तिपूर्वं श्रीमद्वैष्णवसंहिता प्रणम्य च पुनः पुनः भागवता ऊचुः सर्वसद्गुणसम्पन्ना सद्गुरो करिणा करुणानिधे व्यासपीठस्याधिपते पुराणाचार्यते नमः यो व्यासः कथयामास पुरा विष्णोः कथां शुभां स एव वैष्णवानां च कथां वक्तुभ्यागतः एवं मन्यामहे देव तस्मात् करुणया विभो अध्यारोह व्यासपीठं सुप्रसन्नो जगद्गुरो अभिषिक्तो वैष्णवैस्तं दिव्यसिंहासने स्थितः आज्ञापय कृपासिन्धो शिष्यानस्मान् जगद्गुरो कलिसाम्राज्यनाशाय रामसाम्राज्यवृद्धये श्रीमन्ने सद्गुरुराजेन्द्रालोके दिग्विजयं कुरु इत्युक्तः सद्गुरुस्तद्यः साधुभिः विमलाशयैः आरुरोह व्यासपीठं पूर्णतन्द्रतमाणः व्यासपीठस्थितं देवं सुप्रसन्नं जगद्गुरुम् अभ्यजिञ्जन्ने महात्मानः हरिकीर्तनपूर्वकं चक्रुः पुष्पाञ्जलिं सर्वे साधवः नृतुर्जगुः छत्रञ्च तामरयुगं जगुः शिष्यसत्तमाः विजयी भवलोकेऽस्मिन्ने सदा सर्वत्र सद्गुरो इति सर्वेऽपि सानन्दं जगर्जुः प्रेममोहिताः पट्टाभिषिक्तः भगवान् सद्गुरुः प्रेमपूर्वकं शिष्यैः सर्वैश्च संयुक्तः चकार हरिकीर्तनम्